होदानस्य बर्हिषि सन्नो देवी अभिस्तयावो भवन्तु गीतगे अय्योर्विश्वमङ्गुरः नमश्वरादप्रसन्नवक्षे याहिना देवामभागुम्भ्येन ऋष्वेण रक्तसुरेन्द्रो नानास्ताभिविद्यरक्तशस्तपिष्टैः तवक्षमासः श्रियावरञ्जनस्पृशतशराशोतिशानः तवो विश्वेज्ञे विद्वापदङ्गानसन्धिराजसर्वविश्वविवाः विशस्तुः नमः ओं संसारवैरिणे नमः ओं कंसारये नमः ओं मुरारये नमः ओं नरकान्तकाय नमः ओं अनादिब्रह्मचारिणे नमः ओं कृष्णाभ्यसनकर्षकाय नमः ओं शिशुपालशनक्षेत्रे नमः ओं दुर्योधनकुलान्तकाय नमः ओं विदराक्रूरमरणाय नमः ओं विश्वरूपप्रदर्शकाय नमः ओं सत्यवादे नमः ओं सत्यसङ्कल्पाय नमः ओं सत्यभावाय नमः ओं जयिने नमः ओं सुभद्रापूर्वजाय नमः ओं विष्णवे नमः ओं भीष्ममुक्तिप्रदायकाय नमः ओं जगद्गुरवे नमः ओं जगन्नाथाय नमः ओं वेणनाथविशारदाय नमः ओं वृषभासुरविध्वंसने नमः ओं बाणासुरबलान्तकाय नमः ओं युधिष्ठिरप्रतिष्ठात्रे नमः ओं बलिहरवर्गामदंशकाय नमः ओं पार्थसारथये नमः ओं अव्यक्ताय नमः ओं गीतामृतमहोदधये नमः ओं कालीयवनमाणिक्यरञ्जितश्रीपदाम्बुजाय नमः ओं दामोदराय नमः ओं यज्ञभोक्तरे नमः ओं दानवेन्द्रविनाशकाय नमः ओं नारायणाय नमः ओं परब्रह्मणे नमः ओं पन्नजासनवाहनाय नमः ओं जलक्रीडासमासक्तगोपीवस्त्रामहारकाय नमः ओं पुण्यश्लोकाय नमः ओं तीर्थवये नमः ओं वेदवेद्याय नमः ओं दयानिधये नमः ओं सर्वदेवात्मकाय नमः ओं सर्वग्रहरूपिणे नमः ओं परात्पराय नमः ओं अच्युताय नमः ओं अनन्ताय नमः ओं गोविन्दाय नमः ओं केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः ओं गोविन्दाय नमः ओं विष्णवे नमः ओं मधुसूदनाय नमः ओं त्रिविक्रमाय नमः ओं वामनाय नमः ओं श्रीधराय नमः ओं ऋषिकेशाय नमः ओं पद्मनाभाय नमः ओं दामोदराय नमः ओं संकर्षणाय नमः ओं वासुदेवाय नमः ओं प्रद्युम्नाय नमः ओं अनिरुद्धाय नमः ओं पुरुषोत्तमाय नमः ओं मधोक्षजाय नमः ओं नारसिंहाय नमः ओं अच्युताय नमः ओं जनार्दनाय नमः ओं उपेन्द्राय नमः ओं हरये नमः ओं श्रीकृष्णाय नमः ओं आवागिनमस्तैर्देवताभ्यो नमः नानाविधपरिपादोपादावच्छेदे समस्तदेवताभ्यो नमः धूममाघ्रापयामि ब्राह्मणोः सुमुखरासीत् बाहुलगण्यकृतः पूर्वोदरस्य गन्धैष्यः अध्यासं शूद्रो अजायत ॐ नमो नारायणाय दिव्यमङ्गलदीपं समर्पयामि ॐ भूर्भुवस्सुवः चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत आवागनमस्तदेवताभ्यो नमः नित्यमङ्गलदीपं दर्शक निवेदयामि आदमनीयं समर्पयामि भूर्भुवस्सुवः नाभ्या आसीदन्तरिक्षं श्रीकृष्णोऽद्यौ समवत्तर तद्भ्यां गोविन्दश्रोत्राग तथा लोकागमनकल्पयन् ॐ नमो नारायणाय कर्पूरताम्बूलं निवेदयामि समस्तोपचारान् समर्पयामि दीपाराधन प्रार्थना ओम राजाधिराजाय प्रसज्ञसागिने नमो गणिम्बैः श्रवणाय कुर्महे तमे कामनाकामनामानमज्जन् कामेश्वरो वैः श्रवणो ददातु वेदाय वै श्रवणाय महाराजाय नमः आवाहनमस्तेभ्यो नमः सर्वोपचारार्थे कर्पूरनीराजनं दर्शयामि आचमनीयं समर्पयामि रक्षां धारयामि ओम हराः ஒருத்தர் வாங்கி நல்லது கற்பூரம் காமிச்சிருக்கோம் ஒருத்தர் புஷ்பம் கொடுத்துட முடியும்
పుష్పతో వచ్చి ప్రార్థన பண்ணிட்டு కలస్త్ర మంత్రముద్ర வந்து பண்ண போறோம். ఓం యోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాహం వశువాన్ భవతి చంద్రమావాహపాం పుష్పం పుష్పవాన్ ప్రజావాహం వశువాన్ భవతి యదేవం వేద యోపామాయతనం వేద ఆయతనవాన్ భవతి అగ్నిర్వాహపామాయతనం ఆయతనవాన్ భవతి योऽग्नेमागतनं वेद आगतनवान् भवति आपो वाहग्नेरागतनम् आगतनवान् भवति यदेवं वेद योपामागतनं वेद आगतनवान् भवति वायुर्वाहपामागतनम् आगतनवान् भवति यो वायोरागतनं वेद आगतनवान् भवति आपो वै वायोरागतनम् आगतनवान् भवति यदेवं वेद योपामागतनम् देवो देवेभ्यो मनते भजमग्ने मानु